निर्विघ्नार्थं हरिषाद्या देवा अपि भजन्ति यं मन्त्र्यै स वक्रतुण्डोर्च इति गणेशसम्मतम्। जगत्सृष्ट्यादिहेतुसा वराश्रुत्युक्तदेवता गणानां त्वेति मन्त्रेण स्तुता गृहत् समदर्शिना। इत्युक्तं तत्त्वपुराणे तो गणेशो ब्रह्मणस्पति महाकविर्ज्येष्ठराज श्रूयते मन्त्रकृतश्च सः। मन्त्रं वदत्युक्तमेष प्रनूनं ब्रह्मणस्पति यस्मिन्निन्दान्द्रयः सर्वे देवा ओंकासि चक्रिरे। सः प्रभु सर्वतः पाता योरेवान्यो अमीवः अतोर्चोर्सो यश्चतुरो वसुवित्पुष्टिवर्धनः। वक्रतुण्डोऽपि सुमुखः साधून्गतापि चोर्ध्वगः ये मुं नार्चतिं ते विघ्नै पराभूता भवन्ति हि। ये दुर्वाङ्कुरलाचाध्यै पूजयन्ति शिवात्मजम् ऐहिकामुष्किकान् भोगान् भुक्त्वा मुकिन्तवज्रन्ति ते। निर्विघ्नार्थं हरिषाद्या देवा अपि भजन्ति यं मन्त्र्यै स वक्रतुण्डोर्च इति गणेशसम्मतम्। जगत्सृष्ट्यादिहेतुसा वराश्रुत्युक्तदेवता गणानां त्वेति मन्त्रेण स्तुता गृहत् समदर्शिना। इत्युक्तं तत्त्वपुराणे तो गणेशो ब्रह्मणस्पति महाकविर्ज्येष्ठराज श्रूयते मन्त्रकृतश्च सः। मन्त्रं वदत्युक्तमेष प्रनूनं ब्रह्मणस्पति यस्मिन्निन्दान्द्रयः सर्वे देवा ओंकासि चक्रिरे। सः प्रभु सर्वतः पाता योरेवान्यो अमीवः अतोर्चोर्सो यश्चतुरो वसुवित्पुष्टिवर्धनः। वक्रतुण्डोऽपि सुमुखः साधून्गतापि चोर्ध्वगः ये मुं नार्चतिं ते विघ्नै पराभूता भवन्ति हि। ये दुर्वाङ्कुरलाचाध्यै पूजयन्ति शिवात्मजम् ऐहिकामुष्किकान् भोगान् भुक्त्वा मुकिन्तवज्रन्ति ते। इति श्रीवासुदेवानन्द सरस्वती विरचितं गणेशमाहात्म्यं सम्पूर्णम्।
सम्पूर्णम्। निर्विघ्नार्थं हरिषाद्या देवा अपि भजन्ति यं मन्त्र्यै सह वक्रतुण्डोर्च इति गणेशसम्मतम्। जगत्सृष्ट्यादिहेतुसा वराश्रुत्युक्तदेवता गणानां त्वेति मन्त्रेण स्तुता गृहत् समदर्शिना। इत्युक्तं तत्त्वपुराणे तो गणेशो ब्रह्मणस्पति महाकविर्ज्येष्ठराज श्रूयते मन्त्रकृतश्च सः। मन्त्रं वदत्युक्तमेष प्रनूनं ब्रह्मणस्पति यस्मिन्निन्दान्द्रयः सर्वे देवा ओंकासि चक्रिरे। सः प्रभु सर्वतः पाता योरेवान्यो अमीवः अतोर्चोर्सो यश्चतुरो वसुवित्पुष्टिवर्धनः। वक्रतुण्डोऽपि सुमुखः साधून्गतापि चोर्ध्वगः ये मुं नार्चतिं ते विघ्ने पराभूता भवन्ति हि। ये दुर्वाङ्कुरलाचाध्ये पूजयन्ति शिवात्मजम् ऐहिकामुष्किकान् भोगान् भुक्त्वा मुकिन्तवज्रन्ति ते। निर्विघ्नार्थं हरिषाद्या देवा अपि भजन्ति यं मन्त्र्यै सह वक्रतुण्डोर्च इति गणेशसम्मतम्। जगत्सृष्ट्यादिहेतुसा वराश्रुत्युक्तदेवता गणानां त्वेति मन्त्रेण स्तुता गृहत् समदर्शिना। इत्युक्तं तत्त्वपुराणे तो गणेशो ब्रह्मणस्पति महाकविर्ज्येष्ठराज श्रूयते मन्त्रकृतश्च सः। मन्त्रं वदत्युक्तमेष प्रनूनं ब्रह्मणस्पति यस्मिन्निन्दान्द्रयः सर्वे देवा ओंकासि चक्रिरे। सः प्रभु सर्वतः पाता योरेवान्यो अमीवः अतोर्चोर्सो यश्चतुरो वसुवित्पुष्टिवर्धनः। वक्रतुण्डोऽपि सुमुखः साधून्गतापि चोर्ध्वगः ये मुं नार्चतिं ते विघ्ने पराभूता भवन्ति हि।
ये दुर्वाङ्कुरलाचाध्ये पूजयन्ति शिवात्मजम् ऐहिकामुष्किकान् भोगान् भुक्त्वा मुकिन्तवज्रन्ति ते। इति श्रीवासुदेवानन्द सरस्वती विरचितं गणेशमाहात्म्यं सम्पूर्णम्। निर्विघ्नार्थं हरिषाद्या देवा अपि भजन्ति यं मन्त्र्यै सह वक्रतुण्डोर्च इति गणेशसम्मतम्। जगत्सृष्ट्यादिहेतुसा पराश्रुत्युक्तदेवता गणानां त्वेति मन्त्रेण स्तुता गृहत् समदर्शिना। इत्युक्तं तत्त्वपुराणे तो गणेशो ब्रह्मणस्पति महाकविर्ज्येष्ठराज श्रूयते मन्त्रकृतश्च सः। मन्त्रं वदत्युक्तमेष प्रनूनं ब्रह्मणस्पति यस्मिन्निन्दान्द्रयः सर्वे देवा ओंकासि चक्रिरे। सः प्रभु सर्वतः पाता योरेवान्यो अमीवः अतोर्चोर्सो यश्चतुरो वसुवित्पुष्टिवर्धनः। वक्रतुण्डोऽपि सुमुखः साधून्गतापि चोर्ध्वगः ये मुम्नार्चतिं ते विघ्नै पराभूता भवन्ति हि। ये दुर्वाङ्कुरलाचाध्ये पूजयन्ति शिवात्मजम् ऐहिकामुष्किकान् भोगान् भुक्त्वा मुकिन्तवज्रन्ति ते। निर्विघ्नार्थं हरिषाद्या देवा अपि भजन्ति यं मन्त्र्यै सह वक्रतुण्डोर्च इति गणेशसम्मतम्। जगत्सृष्ट्यादिहेतुसा पराश्रुत्युक्तदेवता गणानां त्वेति मन्त्रेण स्तुता गृहत् समदर्शिना। इत्युक्तं तत्त्वपुराणे तो गणेशो ब्रह्मणस्पति महाकविर्ज्येष्ठराज श्रूयते मन्त्रकृतश्च